ओम हिरण्यवर्णाम हरिणीं सुवर्णरजस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो मावह तां मावह जातवेतो लक्ष्मीमण्डपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणाम् अश्वपूर्वारतमध्यामस्ति नागप्रबोधिनीं श्रियं देवीं पह्वये श्रीमादेवीं सुतां कां सोऽस्मितां हिरण्यप्राकारमाजां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णां तानिमो पह्मये श्रियम् चन्द्रप्रभा समशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्येय लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोधिरातो वनस्पतिस्तववृक्षोद बिल्व तस्य फलानि तपसानुगन्तु मायान्तरायाक्ष बाह्यालक्ष्मी उपैतु मां देवसक कीर्तिसमयिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सुत्पिपासामलां ज्येष्ठामलक्ष्मीं जातायाम् अभूतिम समृद्धिं च सर्वां निर्मृत मे गृहात् कन्दद्वारां दुरादर्शां नित्यपुष्टां करिष्णीम् ईश्वरे गुं सर्वभूतानां तानिमो बह्वेश्यं मनसः काममाकूर्तिं वाचस्पत्यमसीमहि पशूनां रूपमन्यसमयि श्रीशे रामेशः कर्दमेन प्रजाभूतामयि सम्भव कर्दमान् श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपश्यजन्तस्निग्धानि जिग्नीतवस मे गृहे निषदेवी मातरं श्रियं वासे मे कुले आर्द्रां करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो माव आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेतो माव तां माव जातवेतो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् निन्देयं पुरुषाणहम् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहे तन्नो लक्ष्मी च प्रचोदयात्।